मासः अव्ययीभावसमासश्च। अव्ययीभावः। सम्यक्, बहु उत्तमं। तर्हि अहं प्रेजेण्ट् करोमि, पुनरेकवारं पश्यामः। झटिति झटिति पश्यामः, पुनः अग्रे विषयं सारयिष्यामः। क्षणमेकम्। अस्तु, अस्तु। एतद् दृश्यते इदानीं? दृश्यते खलु? आं दृश्यते। अस्तु, तर्हि पश्यामः एकवारम्। अस्माभिः सर्वादौ समासस्य सामान्यपरिचयः दृष्टः आसीत्। समासः कः भवति एतस्य विषये अस्माभिः दृष्टः आसीत्। समसनं समासः, एतत् सर्वम् अस्माभिः स्मृतं स्यात्। पुनः सार्थकं पदम् एव सार्थकेन पदेन सह युक्त्वा सार्थकं पदं निर्माति, तदानीं समस्तं पदं निर्मीयते इत्यपि अस्माभिः दृष्टं। पुनः समासे विशेषांशानां विषये अस्माभिः चर्चितमासीत्। ये किमपि न वक्तुम् इच्छन्ति इदानीं तेषां म्यूट्, तेभिः मैक् म्यूट् कर्तुं शक्यते। तर्हि समासे विशेषांशः अस्माभिः दृष्टः आसीत्। द्वयोः सुबन्तयोः समासः भवति सामान्यतया, क्वचित् बहूनामपि सुबन्तानां समासः भवति, यथा द्वन्द्वस्य उदाहरणम् अस्माभिः स्वीकृतः आसीत्। पुनः परस्परान्वितयोः एव सुबन्तयोः समासः भवति। अनन्वितस्य इत्युक्ते यस्य सम्बन्धः न भवति सुबन्तस्य, तादृशस्य सुबन्तस्य समासः न भवति। एतदस्माभिः चर्चितमासीत्। पुनः समासे पदद्वयम् अस्ति चेत् एकं पूर्वपदं, तत्र पूर्वपदत्वेन एकस्य व्यवहारः भवति प्रथमस्य, पुनः द्वितीयं यत् पदं तस्य उत्तरपदरूपेण व्यवहारः भवति। पुनः समासप्रक्रियायाम् अस्माभिः अंशद्वयं दृष्टमासीत्। यत् पदद्वयं यद् भवति, पूर्वपदम् उत्तरपदं च, तत् प्रातिपदिकरूपेण स्थितं भवति। पुनः समुदायात् विभक्तिः आयाति, इत्युक्ते विभक्तिरहितं यत् पदद्वयं युक्तं भवति तस्मात् समुदायात् पुनः विभक्तिः आयाति। ततः परम् अस्माभिः दृष्टमासीत् समासः वृत्तेः एकः भेदः अस्ति, इत्युक्ते पञ्चवृत्तयः सन्ति। कृत् तद्धित् समास एकशेष सनाद्यन्त धातवः, तेषु वृत्तिषु एकः वृत्तिः समासः अपि भवति, अतः समासः वृत्तिः। पुनः वृत्त्यर्थावबोधकं यद् वाक्यं भवति तदेव विग्रह शब्देन उच्यते, तद् वाक्यम् एव विग्रहः इति शब्देन व्यवह्रियते। एतदपि अस्माभिः दृष्टमासीत्। यथा दशरथपुत्रः इत्यस्य अर्थः अस्ति दशरथस्य पुत्रः, अतः अयम् एव विग्रहः इत्यपि उच्यते। सम्यक् अस्ति खलु? पुनः विग्रहः कतिविधः अस्ति? द्विविधः। स्मर्यते? मम ध्वनिः श्रूयते? आं महोदय। अस्तु, विग्रहः द्विविधः अस्माभिः तत्रापि चर्चितः, स्वपदविग्रहः अस्वपदविग्रहः च। इत्युक्ते समासघटकैः पदैः समस्तपदेन सह यदा विग्रहः क्रियते तदानीं स्वपदविग्रहः इत्युच्यते। पुनः समस्तपदे यत् पदं नास्ति तादृशेन पदेन यदा विग्रहवाक्यं सन्दर्श्यते तदानीम् अस्वपदविग्रहः इत्युच्यते। सम्यक्, एतावत् पर्यन्तम् अस्माभिः प्रथमदिवसे दृष्टमासीत्। पुनः द्वितीये दिवसे ततः अग्रे अस्माभिः दृष्टमासीत् समासभेदाः। समासभेदाः इत्युक्ते समासस्य भेदचतुष्टयम् अस्माभिः दृष्टमासीत्। तत्पुरुषसमासः, बहुव्रीहिसमासः, द्वन्द्वसमासः, अव्ययीभावसमासश्च। तत्रापि तेषां सर्वेषामपि समासानां लक्षणम् अस्माभिः दृष्टमासीत्। लक्षणम् इत्युक्ते चिह्नं, कथं वयं ज्ञातुं शक्नुमः कीदृशः अयं समासः अस्ति। तर्हि तत्पुरुषसमासः कीदृशः भवति? उत्तरपदार्थप्रधानः तत्पुरुषः। कीदृशः भवति तत्पुरुषसमासः? वदन्ति वा? वदन्तु। उत्तरपदार्थप्रधानः इति तत्पुरुषसमासः। पुनः बहुव्रीहिसमासे कस्य प्रधानता भवति? अन्यपदार्थप्रधानः इति। अन्यपदार्थप्रधानः बहुव्रीहिः, अर्थात् पूर्वपदम् उत्तरपदं च यद् भवति समासे तयोः
यः यः अर्थः विहाय विद्यते तद् विहाय अन्यः कश्चन अर्थः प्रधानतया समासेन उच्यते, तदानीं बहुव्रीहिसमासः। पुनः द्वन्द्वसमासः अस्माभिः चर्चितः आसीत्, उभयपदार्थप्रधानः द्वन्द्वः इत्युक्ते पदद्वयमपि यत्र प्रधानं भवति, द्वयोः पदयोः यत्र अर्थः प्रधानः भवति, तादृशः समासः द्वन्द्वसमासः। पुनः अव्ययीभावसमासः, अव्ययीभावसमासविषये अस्माभिः चर्चितमासीत् सामान्येन पूर्वपदार्थप्रधान अव्ययीभावः। पुनः अस्माभिः किञ्चिदिव चर्चाप्रसङ्गे एतदपि चर्चितमासीत्, पूर्वपदं तत्र अव्ययं भवति, पुनः समस्तं पदम् अपि अव्ययत्वेन व्यवह्रियते। अव्ययीभावसमासः अपि अव्ययसंज्ञकः भवति। पुनः उदाहरणानि एकैकशः अस्माभिः दृष्टानि आसन्, अस्माभिः स्मर्यत एव। ततः परं तत्पुरुषस्य भेदाः अस्माभिः चर्च्यन्ते स्म। तत्पुरुषस्य भेदः चर्चितः आसीत् खलु, कति भेदाः सन्ति तत्पुरुषस्य वदन्तु। सामान्येन कति भेदाः सन्ति तत्पुरुषस्य? भेदचतुष्टयम् अस्माभिः दृष्टमासीत् खलु। पुनः अवान्तर्भेदाः दृष्टाः, स्मर्यते? वदन्तु। हरि ओम्, ध्वनिः श्रूयते? चत्वारि भेदाः सन्ति। हाँ, सामान्य तत्पुरुष, सम्यक्, तदनंतर कर्मधार है तत्पुरुष, दिगु और नई प्रवृत्त है। एवं प्रकारेण भेदचतुष्टयम् अस्य अस्माभिः कर्तुं शक्यते सामान्येन। पुनः सामान्य तत्पुरुषसमासविषये अस्माभिः चर्चितमासीत् यत् विग्रहवाक्ये प्रथमं पदं यस्यां विभक्तौ भवति तदाधारेण अस्य भेदाः कृताः सन्ति। सम्यक्। सामान्य तत्पुरुषसमासे तत्पुरुषसमासस्य प्रथमः यः भेदः अङ्गीकृतः सामान्य तत्पुरुषसमासः, तत्रापि प्रथमा तत्पुरुषसमासः, द्वितीया तत्पुरुषसमासः, तृतीया तत्पुरुषसमासः, चतुर्थी तत्पुरुषः, पंचमी तत्पुरुषः, षष्ठी तत्पुरुषः, सप्तमी तत्पुरुषः च अस्माभिः दृष्टः आसीत्। अयं भेदः केन आधारेण कृतः अस्ति? विग्रहवाक्ये प्रथमं पदम् इत्युक्ते यस्यां विभक्तौ अस्ति तदाधारेण। समस्ते पदे इत्युक्ते कीदृशी विभक्तिः अस्ति तेन प्रयोजनं नास्ति, किन्तु विग्रहवाक्ये प्रथमं पदं यस्यां विभक्तौ अस्ति, यथा एकम् उदाहरणम् अत्र द्रष्टुं शक्नुमः, द्वितीया तत्पुरुषस्य गृहं गतः अथवा तृतीया तत्पुरुषस्य नखैः भिन्नः, तर्हि विग्रहवाक्यम् अस्ति नखैः भिन्नः, नख भिन्नः इति समस्तं पदमस्ति। नखैः इत्यत्र तृतीया विभक्तिः अस्ति, अतः अयं तृतीया तत्पुरुष एते एवं रूपेण अस्य नामकरणं कृतमस्ति। इति सामान्य तत्पुरुषस्य सप्तभेदाः अस्माभिः दृष्टाः आसन्। दृष्टाः खलु? एतावत् पर्यन्तम् अस्माभिः द्वितीयदिवसे दृष्टमासीत्। इदानीम् अग्रे चलामः। तत्पुरुषस्य पुनः पश्यन्तु, अस्माभिः भेदचतुष्टयं दृष्टं खलु। द्वितीयः भेदः कः आसीत् अत्र? कर्मधारयः। कर्मधारयः। अद्य कर्मधारय विषये चर्चयामः। सम्यक् अस्ति? अग्रे चलामः। तर्हि कर्मधारयः कः भवति? तत्र सामान्येन इत्युक्ते अवगच्छामः, पूर्वं पुनः पश्यामः। इत्युक्ते सामान्यविभक्त्यन्तं यदा भवति पदद्वयं, समासे पदद्वयम् अस्ति खलु, पूर्वपदम् उत्तरपदं च। कति पदानि भवन्ति सामान्येन समासे? पूर्वपदं भवति, उत्तरपदं च भवति, भवति खलु? वदन्तु। आम् आम्। तत्र पदद्वयम् अपि, पूर्वपदम् उत्तरपदं च, यदा पदद्वयं समानविभक्त्यन्तं भवति तदानीं कर्मधारयः इति सामान्यः अस्य कश्चन परिचयः अस्ति। पदद्वयमपि समानविभक्त्यन्तं। यथा पश्यन्तु, इदानीम् अस्माभिः सद्यः यद् उदाहरणं चर्चितम् अस्ति तृतीया तत्पुरुषस्य, तत्र नख भिन्नः इति उदाहरणं स्वीकृतं। नखैः भिन्नः, अत्र नखैः इत्यत्र तृतीया विभक्तिः अस्ति, पुनः भिन्नः इत्यत्र का विभक्तिः अस्ति? वदन्तु।
भिन्नः सामान्येन प्रथमा विभक्तिः अस्ति अत्र सम्यक् नखैः भिन्नः नख भिन्नः अत्र पुनः एतत् पश्यन्तु इत्युक्ते चोरात् भयं चोरभयम् एतद् उदाहरणमपि अस्माभिः दृष्टमस्ति खलु चोरात् इत्यत्र पंचमी विभक्ति चोरात् पुनः भयम् इत्यत्र प्रथमा विभक्तिः अस्ति खलु सम्यक् वक्तुं शक्नुमः समानविभक्त्यन्तं नासीत् सम्यक् किन्तु यदा समानविभक्त्यन्तं भवति एतत् पश्यन्तु एकवारम् इतोपि तत् पश्यामः एतद् अस्ति खलु समानविभक्त्यन्तं कुत्र नास्ति अत्र पश्यन्तु अत्र उदाहरणं पश्यामः देवानां पूजकः अत्र देवानां अत्र षष्ठी बहुवचनम् अस्ति खलु पुनः पूजकः अत्र प्रथमा विभक्तिः कार्ये कुशलः अत्र कार्ये इत्यत्र सप्तमी विभक्तिः कुशलः इत्यत्र प्रथमा विभक्तिः समानविभक्तिकत्वं नास्ति खलु सम्यक् किन्तु किमिति ध्वनिः स्पष्टः नास्ति अन्ये म्यूट् कुर्वन्ति चेत् ध्वनिः स्पष्टः आयाति पुनः वदन्तु स्पष्टः नास्ति पुनः वदन्तु कृपया कश्चन प्रश्नः अस्ति पुनः वदन्तु अस्तु अग्रे चलामः तर्हि सप्तमी तत्पुरुषे अथवा पंचमी तत्पुरुषे षष्ठी तत्पुरुषे तृतीया तत्पुरुषे वा अस्माभिः दृष्टमस्ति विग्रहवाक्ये समानविभक्तिकत्वं शब्दानां न भवति यथा कार्ये कुशलः इत्यत्र सप्तम्यन्तं कार्ये इति पदमस्ति पुनः कुशलः इति प्रथमान्तम् अस्ति अतः अत्र सामान्य तत्पुरुषे एते अन्तर्भवन्ति प्रथमपदस्य विभक्त्याधारेण अयं भेदः कृतः किन्तु अग्रे यः भेदः अस्ति तत्पुरुषस्य कर्मधारयः इति तत्र किं कार्यं भवति तत्र समानविभक्तिकत्वं भवति विग्रहवाक्ये पदद्वयमपि समानविभक्त्यन्तं भवति तत्रापि प्रायः प्रथमान्तम् एव पदं भवति कीदृशं पदं भवति विग्रहवाक्येपि वदन्तु प्रथमान्तं पदं भवति सम्यक् सम्यक् अस्ति तो केवल प्रथमा विभक्ति में ही कर्मधारय होगा और किसी और विभक्ति में हो वो नहीं होगा किसी और विभक्ति में नहीं देखने को मिलता है बाहुल्य यही है प्रथमा विभक्ति में ही दोनों पद रहते हैं सामान्य अवगम हमको यही करना है अस्तु दोनों पद दो पद होते हैं ना पूर्व पदम उत्तर पदं च पदद्वयमपि दोनों पद समान विभक्तिक होंगे पहला प्रथमः तु अयम् अस्ति नियमः पुनः द्वितीयः परिचयः अस्य अस्ति पदद्वयमपि प्रथमान्तम् अस्ति सम्यक् एतत् परिचयद्वयम् अस्माभिः स्मरणीयं सम्यक् अत्र द्वितीयं वाक्यं यद् लिखितम् अस्ति तत् पश्यन्तु विग्रहवाक्ये पदद्वयमपि समानविभक्त्यन्तं प्रथमा विभक्त्यन्तं भवति अर्थात् पदद्वयमपि समानविभक्त्यन्तम् अस्ति तत्रापि विभक्तिः का भवति प्रथमा विभक्तिः भवति सम्यक् अयं परिचयः सुस्पष्टः खलु अग्रे चलामः इदानीं इसमें द्वितीय वाक्य जो है प्रधानता जो है पदार्थ है द्वितीय वाक्य की अर्थ की प्रधानता होगी हाँ नहीं ये जो स्लाइड हम देख रहे हैं ना अभी यहाँ पे दूसरा पॉइंट देखिए है ना पहले पॉइंट की चर्चा हम बाद में करेंगे प्रथम जो बिंदु बनाया है उसको हम अभी समझते हैं पहले दूसरे बिंदु को देख लेते हैं ना विग्रह वाक्य में दोनों पद जो हैं वो प्रथमांत होंगे और पहले तो दोनों पदों की समान विभक्ति होनी चाहिए वहां भी प्रायः प्रथमांत पद देखने को मिलते हैं इदानीम् उदाहरणं द्रक्ष्यामः चेदितोपि स्पष्टः भविष्यति अस्तु पुनः इत्युक्ते एतत् सूत्रमस्ति इत्युक्ते एतत् स्मर्तुं बहु आवश्यकम् एतस्य स्मरणं नास्ति अवगच्छामः चेत् प्रयोगः कर्तुं शक्यते तत्पुरुषः समानाधिकरणः कर्मधारयः अर्थात् समानम् एकम् अधिकरणं वाच्यं ययोः पदयोः ते समानाधिकरणे पदे ते अस्यस्त इति समानाधिकरणः ये शास्त्र प्रमाण यहाँ पे जो अभी हमने कहा ना
कि दोनों पदों में समान विभक्ति होनी चाहिए। वहां पे शास्त्र प्रमाण यही है, तत्पुरुषः समानाधिकरणः कर्मधारयः, कि दोनों विभक्तियों का अधिकरण जो है, दोनों पदों में जो विभक्ति है उनका जो अधिकरण है वो एक ही होना चाहिए। इसका क्या अर्थ है कि दोनों पदों के जो वाच्य हैं, है ना, वाचक पद होता है और वाच्य कौन होता है, अर्थ होता है ना। पद जिसको कहता है वो पद का वाच्य कहा जाता है। ठीक, तो जो दोनों पद है ना, दो पद होते हैं समास में, पूर्व पदम उत्तर पदम च, दोनों पदों का वाच्य एक ही होगा। ऐसे जो दो पद हैं उनको क्या कहेंगे, समानाधिकरण। एकाधिकरण में है वो दोनों, ऐसा कहा जाएगा, है ना। ये वाच्य का क्या अर्थ हुआ? वाच्य मतलब पदार्थ को वाच्य हाँ, कहते हैं? वाच्य जो है वो अर्थ होता है ना। वाचक शब्द होता है। जैसे घटः कहा ना हमने, तो हमको एक अर्थ समझ में आया, है ना। जैसे यथा अस्माभिः संगणकम उक्तम, संगणकम ये शब्द है ना। और संगणकम से हमको बोध किसका हुआ, लैपटॉप का या फिर पीसी जो भी है, संगणक है हमारे पास, कंप्यूटर, उसका बोध हुआ ना। तो जिसका बोध हुआ है वो वाच्य है, और जो शब्द हमने बोला है वो वाचक है, वो उस अर्थ को कह रहा है। ठीक है, तो जो दो पद होंगे समास में वो दोनों एक ही अर्थ को कहेंगे, है ना। कर्मधारय में ऐसा ही होता है कि जो दो पद होंगे विग्रह वाक्य में या फिर समास में, जो दो पद हैं पूर्व पद और उत्तर पद, दोनों एक ही अर्थ को कहेंगे, एक ही वस्तु को कहेंगे। ठीक है, सम्यक अस्ति? अस्तु। एतावता स्पष्ट? इसका मतलब एक तरह का ये हो गया, दोनों वाक्यों में जो अन्वय हो रहा है, ऐसा कह सकते हैं। हाँ, अन्वय तो होगा ही, अन्वय के बिना तो समास ही नहीं हो सकता है ना। ये हमने देखा है ना, दोनों का परस्पर संबंध तो होना ही चाहिए। इन दोनों का संबंध है, लेकिन ये जिसको कह रहा है उसी को ये भी कहेगा, उत्तर पद भी उसी को कहेगा। ठीक है, ऐसा होता है कर्मधारय में। अब हम उदाहरण देखेंगे तो और भी स्पष्ट हो जाएगा। आगे चलते हैं। कर्मधारय के बहुत सारे भेद हैं, भेदों की चर्चा बाद में करते हैं, पहले उदाहरण देखते हैं। एक आध उदाहरण देख लेंगे, स्पष्ट हो जाएगा। जैसे नीलः मेघः, है ना, नीलश्च असौ मेघः, नीलश्चासौ मेघः च, ऐसे बोला जाता है इसको, विग्रह वाक्य को। वैसे क्या है, नीलः मेघः, तो नील क्या किसी अन्य चीज को कह रहा है या फिर मेघ को ही कह रहा है? नीलः मेघः एक वाक्य है, सामान्यतया चिंतन करिए। सामान्यम चिंतयन्तु इदानीं। नीलः मेघः, तो नील किसको कह रहा है? नील क्या किसी वस्त्र को कह रहा है या फिर मेघ को ही कह रहा है? मतलब नीला भी जो है वो मेघ के लिए ही बताया गया, उसका विशेषण है। मेघ के लिए ही बताया गया है ना। तो नील कौन है? मेघ ही है। और मेघ जो शब्द है वो किसको कह रहा है? मेघ को ही कह रहा है, अर्थ को ही कह रहा है ना। कोई अर्थ है, नील मेघ, नील मेघ से हम किसी अर्थ को समझते हैं ना, किसी वाच्य को समझते हैं ना। अभी हमने चर्चा की ना वाच्य क्या होता है। तो जो नील मेघ शब्द हमने कहा, उससे हम नीले बादल को समझते हैं ना, है ना, नीला मेघ, है ना, नील बादल को। तो जो नील शब्द है इस समास में, समस्त पद में दो पद है ना, नील पद है और मेघ पद है। तो नील पद किसको कह रहा है? वो भी मेघ को ही कह रहा है, मेघ अर्थ को ही कह रहा है। और मेघ जो पद है वो भी मेघ को ही कह रहा है ना। तो नीला भी मेघ ही है और मेघ शब्द भी मेघ अर्थ के लिए ही प्रयुक्त हुआ है, कह सकते हैं, है ना। हाँ जी। एतावता स्पष्टमस्ति? तर्हि पदद्वयं यदस्ति समासे तयोः वाच्यम् एकम् अस्ति। वदन्तु, वाच्य एक ही है। यथा पश्यन्तु, फलकं दृश्यते, फलकं दृश्यते, नीलमेघः, एका वाच्यम और समान विभक्तियां। हाँ, समान विभक्तिकत्वम, समान विभक्तिक दो पद होंगे उसमें, और उन दोनों पदों का वाच्य एक ही होगा। ये क्या है? ये वाचक है ना। ये वाचक है ना, और वाच्य कौन है? कोई अर्थ है ना, ये वाच्य है। सही है। तो वाचक जो होगा, इसमें जो दो पद हैं, इसमें नील पद है और मेघ पद है।
इन दोनों का वाच्य एक ही होगा, अर्थात नील भी मेघ ही है और मेघ शब्द भी मेघ को ही कह रहा है, दोनों का वाच्य एक हो गया। सम्यक् अस्ति। तर्हि कर्मधारये एवं भवति, पदद्वयं समान विभक्तिकं भवति, दोनों में एक ही विभक्ति होती है। अब देखिए नीलः जो है, नीलो मेघः लिखा है ना, यहाँ पे संधि विच्छेद करेंगे तो नीलः है और मेघः है, दोनों में कौन सी विभक्ति है? प्रथमा है ना, तो दोनों ही समान विभक्तिक हैं, एक ही विभक्ति है। और हमने जो चर्चा की, दोनों पद एकाधिकरण समानाधिकरण होने चाहिए, मतलब दोनों का वाच्य एक होना चाहिए। नील का भी वाच्य जो है वो मेघ ही है और मेघ का वाच्य भी मेघ ही है ना, स्पष्टमस्ति। तो ऐसा जो समास होगा, ऐसा जो तत्पुरुष समास होगा, उसको क्या कहेंगे? कर्मधारय तत्पुरुष समासः, है ना। अब तत्पुरुष का सामान्य जो होता है, सामान्य लक्षणम किमस्ति तत्पुरुषस्य? पूर्व पदम प्रधान, पूर्व पदार्थ प्रधानम भवति अथवा उत्तर पदार्थ प्रधानम भवति? उत्तर पद प्रधानम भवति। अत्र उत्तर पदम किमस्ति? मेघ पदम। अस्य प्राधान्यम अस्ति मेघ एव उच्यते। अस्य वर्णः नीलः अस्ति, सः भिन्नः विषयः, किन्तु प्राधान्यम् उत्तरपदस्य अस्ति। सम्यक्। नील मेघः वर्तते, कः वर्तते? मेघः वर्तते। तो तत्पुरुषस्यापि लक्षणं संघटते, पुनः कर्मधारयस्य सामान्यं यल्लक्षणम् अस्ति तदपि संघटते। सम्यक् अस्ति, एतावता स्पष्टम्। अग्रे चलामः। फिर कर्मधारय के अवान्तर भेद हम कर सकते हैं, सामान्यतया शृणुमः, पुनः स्पष्टं भविष्यति शनैः शनैः। विशेषण पूर्वपदः इत्युक्ते पदानां प्रकृत्याधारेण अयं भेदः कृतः अस्ति, कि पदों की प्रकृति क्या है, क्या वो विशेषण पद हैं, विशेष्य पद हैं, उपमान पद हैं, या फिर अवधारण बोधक हैं, या फिर संभावना को कह रहे हैं। ऐसे कुछ पदों की प्रकृति को लेकर पदानां प्रकृत्याधारेण कर्मधारयस्य भेदाः कृताः सन्ति। अत्र कति भेदाः दृश्यन्ते? 1 2 3 4 5 6 7 8 9 भेदाः दृश्यन्ते। यद्यपि नवमः यः भेदः अस्ति, अत्र मयूरव्यंसकादि इति दृश्यते खलु। नवमः यः भेदः अस्ति मयूरव्यंसकादि, तस्य वस्तुतः अत्र परिगणनं सामान्य दृष्ट्या कृतमस्ति। एकम् उदाहरणद्वयं वा कर्मधारयस्य तत्र सम्प्राप्यते, अन्येषामपि समासानां तत्र उदाहरणं दृश्यते। इदानीं चर्चयामः। अस्तु, पूर्वं किं किम् अस्ति तत् पश्यामः। विशेषण पूर्वपदः श्रुत्वैव प्रतीयते खलु। विशेषण पूर्वपदः किं प्रतीयते? विशेषण पदस्य चर्चा कृता। पुनः पूर्वपदः, पूर्वपदं यत्र विशेषण बोधकम् अस्ति, तादृशः एकः कर्मधारय समासः भवति। सम्यक्। विशेषणं पूर्वपदं यस्मिन् समासे, तादृशः समासः किम् उच्यते? विशेषण पूर्वपदः समासः। सम्यक् अस्ति, कि जिस समास में पदद्वयं भवति, पूर्वपदम् उत्तरपदं, समान विभक्तिकत्वं भवति, पदयोः वाच्यं समानं भवति, उसमें भी पूर्व पद जब विशेषण बोधक होगा तो इस कर्मधारय को क्या कहेंगे? विशेषण पूर्व पद कर्मधारयः। सम्यक्। सम्यक् अस्ति, स्पष्टम् अस्ति, वदन्तु। आम् आम्, स्पष्टम् अस्ति। पुनः द्वितीयः भेदः अस्यैव अस्ति, विशेषण उत्तरपदः यस्य उत्तरपदं विशेषण बोधकम् अस्ति। समस्ते पदे उत्तरपदं यस्य विशेषण बोधकं भवति, तादृशः कर्मधारयः अपि एकः दृश्यते। अग्रे उदाहरणानि एतस्य स्वीकरिष्यामः वयं। पुनः विशेषण उभयपद कर्मधारयः अपि दृश्यते, इत्युक्ते तादृशः कर्मधारय समासः दृश्यते यत्र पदद्वयमपि विशेषण बोधकम् एव भवति, विशेष्यं किञ्चित् अन्यत् भवति। पुनः उपमान पूर्वपदः कर्मधारय समासः, अर्थात समस्ते पदे पूर्वपदम् उपमान बोधकं भवति। उपमानं किं भवति? यस्य उपमा दीयते, यस्य कृते उपमा दीयते तदुच्यते खलु उपमानं। भवति खलु, सामान्येन वयं जानीमः। न उपमेयं तद् भवति, उपमानं भवति येन उपमा दीयते। सम्यक् अस्ति।
पुनः उपमान पूर्वपदः एकः, द्वितीयः भेदः तदाधारेणैव अस्ति, उपमान उत्तरपदः अस्ति खलु। उत्तरपदम् उपमानबोधकं भवति तत्र। पुनः अग्रे भेदः यः कृतः अस्ति अवधारण पूर्वपदः, इत्युक्ते पूर्वपदम् अवधारणबोधकं भवति। पुनः संभावना पूर्वपदः, संभावनाबोधकं पूर्वपदं भवति। पुनः मध्यमपदलोपः अपि एकः भेदः कर्मधारयस्य विद्यते, यत्र विग्रहवाक्ये मध्ये यत् पदं भवति तस्य लोपः भवति। एते भेदाः सन्ति। सम्यक् सामान्येन स्पष्टमस्ति। पुनः उदाहरणं पश्यामः, इतोपि स्पष्टं भविष्यति। अग्रे चलामः। वदन्तु। आम्। अस्तु, पुनः अन्तिमः यः भेदः अस्ति मयूरव्यंजकादि। अयम् एकः गणः विद्यते। व्याकरणशास्त्रे बहूनां गणानां संरचना कृता अस्ति। सम्यक् अस्ति। यथा अजादिगणः अस्ति, पुनः मयूरव्यंजकादिगणः अस्ति, पुनः अन्येपि इत्युक्ते गणाः तत्र संरचिताः वर्तन्ते शास्त्रप्रक्रिया निर्वाहाय। तेषु मयूरव्यंजकादि कश्चन गणः विद्यते, यत्र शब्दाः पठिताः सन्ति, तेषां पुनः निपातनं क्रियते। इत्युक्ते तत्र सूत्रं नास्ति। मयूरव्यंजकादि एक गण है ना, उसमें बहुत सारे शब्द पढ़े हैं। पुनः उन शब्दों में समास है, अवान्तर समास है, लेकिन कोई समास प्रक्रिया होती नहीं है, वो सब निपातित हैं, बिना सूत्र के वैसे ही हमको प्रयोग करना है, उनकी किसी सूत्र से सिद्धि हो या ना हो। ऐसा एक मयूरव्यंजकादिगण है। उसमें जो शब्द पढ़े हैं तत्र अस्माभिः कल्पना क्रियते समासः कीदृशः भवितुम् अर्हति। तो वहां पे केचन शब्दाः एतादृशाः भवन्ति यत्र कर्मधारय समासः दृश्यते, केचन शब्दाः तादृशाः यत्र बहुव्रीहि समास, केचन तादृशाः यत्र सामान्य तत्पुरुष, इत्युक्ते एवं भूताः शब्दाः तत्र सन्ति। तत्र कर्मधारयस्यापि शब्दाः दृश्यन्ते, अतः मयूरव्यंजकादि अपि एकः भेदः अस्ति कर्मधारयस्य इत्येवं परिगणितः विद्यते। सम्यक् एतद् आधारेण अयम् अस्ति। मयूरव्यंजकादि केवलं कर्मधारयः अस्ति एवं वक्तुं न शक्यते। सम्यक् अस्ति। ये जब हम शास्त्र में बहुत प्रवेश करेंगे ना, थोड़ा सा व्याकरण शास्त्र में चलेंगे तो और भी हमको स्पष्ट होगा। अभी सामान्यतया हम जान लेते हैं, है ना। सम्यक् अस्ति। अग्रे उदाहरणानि पश्यामः। तो ये अंतिम वाला अभी नहीं। हाँ, अंतिम वाला जो है अभी ये अंतिम वाला वो हमारे पाठ में नहीं है। अच्छा, हमारे पाठ के लिए वो नहीं है ऐसे। नहीं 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 नहीं, आप इसको ध्यान में रखिए जरूर, क्योंकि जब हम पढ़ते हैं ना कोई विषय तो हमको देख लेना चाहिए एक बार सारा विषय, है ना। इसलिए ये एक बार चर्चा कर ले रहे हैं, इसकी बहुत आवश्यक नहीं था। ये मयूरव्यंजकादि कर्मधारय एवं न भवति, कर्मधारय के भेद भी उसमें मिलते हैं। अभी उदाहरण देखेंगे ना और स्पष्ट हो जाएगा, है ना। इसको और समासों में भी हम रख सकते हैं। मयूरव्यंजकादि में बहुत सारे शब्द पढ़े हैं। गणः मया कदाचित् दर्शयिष्यते, अद्य तु न शक्यते, भवति चेत् अग्रिमायां कक्षायाम् अस्माभिः गणः द्रक्ष्यते, भवतां रुचिः भवति चेत्। अस्तु। पुनः इत्युक्ते एतस्य अन्येषु समासेषु अपि अन्तर्भावः भवितुम् अर्हति, किन्तु कर्मधारयस्यापि अत्र उदाहरणानि सम्प्राप्यन्ते। बहुत सारे शब्द हैं, कुछ शब्दों में कर्मधारय समास है, कुछ में बहुव्रीहि भी है। तो जिनमें कर्मधारय है उस आधार पे कर्मधारय में इसका अंगीकार कर लिया है ना। सम्यक् अस्ति। अग्रे चलामः। अस्तु, इदानीम् उदाहरणानि पश्यामः। पूर्वं विशेषण पूर्वपदः कर्मधारयः यः अस्ति, अस्माभिः सद्यः चर्चितः नीलमेघः। नीलमेघः इति शब्दः चर्चितः। नीलश्च असौ मेघश्च, यः नीलः अस्ति स एव मेघः अस्ति। तर्हि नीलपदं कीदृशम् अस्ति? मेघस्य विशेषणम् अस्ति खलु। नीलघटः, यथा नीलवस्त्रं, नील इति विशेषणबोधकं पदम् अस्ति। पुनः समासे पूर्वपदमपि अस्ति, नीलमेघः इत्यत्र पूर्वपदं नील अस्ति, अतः विशेषणपूर्वपदः कर्मधारयः। समानविभक्तिः वर्तते पदद्वये, पुनः पदद्वयोः अपि पदयोः वाच्यं समानं,
पुनः प्रथमं पदं विशेषणबोधकम् अस्ति। तादृशः कर्मधारय समासः उच्यते विशेषणपूर्वपदः कर्मधारयः। सम्यक् अस्ति? सम्यक् अस्ति खलु? अग्रे चलामः। पुनः अस्ति विशेषण उत्तरपदः। अत्र समस्तं पदम् अस्ति वैयाकरण खसूचिः। अत्र वैयाकरणः अस्ति, पुनः खसूचिः अस्ति। खसूचिं जानन्ति? खं सूचयति इत्युक्ते तादृशाः वैयाकरणाः सन्ति। अयं पुनः निन्दनम् अस्ति वैयाकरणानाम्। इत्युक्ते तादृशः वैयाकरणः यं किमपि पृच्छामः, कमपि प्रश्नं पृच्छामः चेत् खं सूचयति, आकाशं पश्यति। तादृशः वैयाकरणः उच्यते वैयाकरण खसूचिः। पुनः खसूचिः एतद् विशेषणम् अस्ति कस्य? वैयाकरणस्य। अस्ति खलु? वैयाकरणः का यः व्याकरणं जानाति। पुनः खसूचिः खं सूचयति, किमपि पृच्छामश्चेत् आकाशं पश्यति। सम्यक्। तर्हि खसूचिः इति विशेषणपदमस्ति। सम्यक्। खसूचिः वैयाकरणः। कीदृशः वैयाकरणः विद्यते? खसूचिः विद्यते। अतः खसूचिः इति विशेषण उत्तरपदमस्ति, इति विशेषणपदमस्ति। पुनः उत्तरपदमपि अस्ति समासे, अस्ति खलु? वैयाकरण खसूचिः इति समस्तं पदमस्ति। अत्र उत्तरपदं किम् अस्ति? वदन्तु। पुनः खसूचि इति पदं किम् अस्ति? विशेषणम् अस्ति। कस्य विशेषणम् अस्ति? वैयाकरणस्य। वैयाकरणस्य। तर्हि विशेषण उत्तरपद कर्मधारय समासः अस्ति। अत्र द्वयोः पदयोः आं वदन्तु। अत्र खसूचि अपि एकः समासः। खं सूचयति इति खसूचि। खं सूचयति, आकाशं सूचयति। सम्यक्। अत्रापि अवान्तर समासः अस्ति, किन्तु अत्र मुख्यतया कः समासः इति पश्यामः। खसूचि शब्दं निर्मितं पूर्वं, पुनः वैयाकरण शब्देन तस्य समासः क्रियते। सम्यक् अस्ति? सम्यक् अस्ति? अग्रे चलामः। तर्हि अयं कर्मधारयः कीदृशः अस्ति? विशेषण उत्तरपदः कर्मधारयः। सम्यक् स्पष्टम् अस्ति? अग्रे चलामः। आम्। पुनः तृतीयम् उदाहरणम् अस्ति शीतोष्णं। तृतीयः भेदः अस्माभिः दृष्टः आसीत् विशेषण उभयपदः कर्मधारयः। एतस्य उदाहरणम् अस्ति शीतोष्णम्। एतत् समस्तं पदम् अस्ति। एतस्य अर्थं पश्यामश्च चेत् शीतं च असौ उष्णं च इत्युक्ते शीतम् अपि अस्ति, उष्णम् अपि अस्ति। किञ्चित् शीतं किञ्चित् उष्णं, शीतोष्णं, ईषदुष्णम् एवं व्यवह्रियते खलु। शीतोष्णम् अस्ति एतत्, न तु अत्यन्तं शीतम् अस्ति न अत्यन्तम् उष्णम् अस्ति, तादृशं शीतोष्णं। पुनः जलम् इति विशेष्यपदम् अत्र योजयितुं शक्नुमः। शीतोष्णम् इति पदे समासः विद्यते। सम्यक्। शीतं च असौ उष्णं च। तर्हि शीतम् इत्यपि विशेषणपदम् अस्ति, उष्णम् इत्यपि विशेषणपदम् अस्ति। पुनः विशेष्यपदम् अन्यत् किमपि विद्यते। सम्यक्। ये द्वंद्व नहीं होगा? शीत और उष्ण दोनों पद जो हैं वो प्रधान हैं। दोनों पदार्थ प्रधान तो हैं, लेकिन यहाँ पर कर्मधारय अंगीकार किया गया है जब दोनों पद विशेषण पद हैं, है ना? क्योंकि दोनों का एकाधिकरण है ना? दोनों के विशेषण विशेष नहीं बताया गया इसलिए नहीं, दोनों का वाच्य एक ही है। जो शीत है वही उष्ण है, जबकि द्वंद्व में क्या होता है? राम कृष्ण, ये हमने देखा था ना। प्रथम पद का अर्थ अलग होता है, दूसरे पद का अर्थ अलग होता है, लेकिन दोनों अलग अलग अर्थों की प्रधानता होती है ना द्वंद्व में। किंतु अत्र किम् अस्ति? पदद्वयं समान विभक्तिकम् अस्ति, किंतु द्वयोः पदयोः वाच्यम् एकम् एव अस्ति। यत् शीतं तदेव उष्णम् अस्ति। अयम् एकः एव अर्थः अस्ति। सम्यक्। शीतोष्णं जलम् इत्येवं व्यवहर्तुं शक्नुमः वाक्यप्रयोगे। तर्हि यत् शीतं तदेव उष्णं। वाच्य जब एक ही हो दोनों का, दोनों पदार्थ प्रधान है, लेकिन ये यहाँ पर तत्पुरुष की अपेक्षा भेद देखने को मिला है, सत्यम। किंतु वाच्य का अर्थ ये हुआ कि दोनों पद
एक ही बात के लिए इंगित कर रहे हैं। हाँ, एक ही वस्तु को कह रहे हैं, वो एक ही अर्थ को कह रहे हैं ना। जो शीतल है वही उष्ण है, शीत और उष्ण का अलग अलग अभिप्राय नहीं है। अस्तु तर्हि शीतोष्णम दोनों ही पद विशेषण पद हैं। ऐसे समान विभक्ति प्रथमांतों का जो समास है तत्किम उच्यते विशेषण उभय पद कर्मधारय समासः। सम्यक् अस्ति। अग्रे चलामः। पुनः चतुर्थः भेदः अस्ति उपमानपूर्वपदः। उपमानपूर्वपदः अत्र पश्यन्तु मेघश्यामः इति उदाहरणम् अस्ति। मेघश्यामः कश्चन अस्ति, मेघ इव श्यामः इति अस्य विग्रहवाक्यम् अस्ति। तर्हि पूर्वपदं यद् अस्ति अत्र मेघश्यामः अनेन पदेन श्यामवर्णः इति प्रमुखतया बोध्यते खलु। कीदृशः श्यामत्वम् अस्ति तस्मिन्, मेघ इव श्यामः अस्ति। यः सः उच्यते मेघश्यामः, घनश्यामः वा उच्यते खलु, कस्यचित् नाम भवति घनश्यामः, मेघश्यामः। तर्हि तस्य अर्थं पश्यामः, मेघ इव श्यामः। श्यामत्वं कीदृशम् अस्ति, मेघ इव अस्ति। तर्हि पूर्वपदं यद् अस्ति मेघपदम्, अत्र समासे मेघश्यामः इति समस्तं पदम् अस्ति। अत्र पूर्वपदं मेघपदं यद् अस्ति तत् उपमानबोधकम् अस्ति। उपमानबोधकम् अस्ति। सम्यक्। उपमेयः कश्चन अन्यः, उपमा केन दीयते, मेघेन दीयते। यादृशः मेघः श्यामः अस्ति तादृशः एव श्यामः अयम् अस्ति इति अभिप्रायः वर्तते। सम्यक्। तर्हि समस्तं पदं किम् अस्ति, मेघश्यामः अस्ति खलु। अत्र पूर्वपदं मेघपदं यदस्ति तत् उपमानबोधकम् अस्ति, अर्थात मेघ इव श्यामः इति इव पदम् अत्र उपमानबोधनाय अत्र योजितम् अस्ति। सम्यक्। अर्थबोधनाय केवलं। समासे अस्य इत्युक्ते लोपादिकं नास्ति, केवलम् अभिप्रायबोधनाय अत्र इव शब्दः प्रयुक्तः विद्यते। मेघ इति उपमानबोधकम् अस्ति इति बोधयितुं केवलं। सम्यक् अस्ति। तो ये किसी दूसरे पद के लिए बता रहा है, मेघ श्यामा कोई और है। हाँ, कोई और है, लेकिन जो मेघ की तरह है और जो श्याम है वो दोनों एक ही है ना। ये कुछ हमको बबरी की तरह से भी तो है, अन्य पद के लिए कह रहे हैं, ऐसा नहीं होगा इसमें। हाँ, ऐसा इसलिए नहीं होगा क्योंकि मेघ का भी अर्थ प्रधान है ना यहाँ पे। श्याम जो है उससे भिन्न तो नहीं है कोई। जिस भी अर्थ को हम कह रहे हैं वो मेघ की तरह श्याम वही है ना। अन्य पदार्थ है लेकिन मेघ का जो वाच्य है वही श्याम का भी वाच्य है ना। दोनों का वाच्य एक ही है, एकाधिकरण है दोनों का। ऐसे ये जो है ना, ये थोड़े थोड़े भेद देखने को मिलते हैं कर्मधारय में। जैसे उत्तर पदार्थ प्रधानम, यहाँ भी हम अगर समन्वय करके देखें तो मेघ इव श्यामः, प्रधानता किस चीज की है, श्याम वर्ण को कहना चाह रहे हैं, हम कहना चाह रहे हैं ना। लेकिन बहुव्रीहि में क्या होता है, पीतम अंबरम यस्य, पीले वस्त्र हैं जिसके, है ना। वस्त्र को नहीं कहते हैं ना, वस्त्र का पीला कहना हमको अभिप्रेत नहीं है ना। लेकिन मेघश्यामः पद में मेघ की तरह श्याम हम वर्ण को कहना चाह रहे हैं ना। चिन्तयित्वा पश्यन्तु। मेघश्यामः कश्चन अन्यः अस्ति सत्यम्, अथवा मेघश्यामः इत्युक्ते मेघ इव श्यामः कश्चन अन्यः पुरुषः अस्ति, किंतु मेघ की तरह श्याम, यहाँ श्याम वर्ण को कहना हम चाह रहे हैं। यहाँ अन्य पदार्थ को नहीं दिखाया। मेघश्यामः यह कश्चन अन्य, वहां भी समानाधिकरण है ना, यह है ना, ऐसा प्रथमांत है, वो भी प्रथमांत ही है। जो मेघ की तरह है वही श्याम भी है, दोनों एक ही अर्थ को कह रहे हैं, है ना। थोड़ा बहुत भेद देखने को मिलता है, इसीलिए इसको अलग से भेद किए हैं इसके, है ना, कि कहीं कहीं पे उत्तर पदार्थ हमको स्पष्टतया उत्तर पदार्थ की प्रधानता नहीं भी प्रतीत होगी, तथापि उपमान पूर्व पदक अगर है तो उसको हम कर्मधारय में लेंगे, और दोनों में समान विभक्तिकत्व होना चाहिए, है ना। सही है। यहाँ कोई प्रथमांत पद ही होगा ना, मेघ श्यामः रामः, कुछ भी ले लीजिए, मेघ की तरह श्याम कोई है ले लीजिए, अथवा मेघ श्यामः इस पद के अर्थ को ही प्रधान बना लीजिए, है ना।
अच्छा, इसमें सभी जितने भी उदाहरण है उसमें प्रथमा विभक्ति के ही उदाहरण हैं। प्रथमा विभक्ति के ही उदाहरण है ये। प्रथमा विभक्त्यंत ही उदाहरण देखने को मिलते हैं हमको कर्मधारय में। अन्य कश्चन प्रश्नः? आगे चले तर्हि अग्रे चलामश्चेत् उपमान उत्तरपदः अन्यद् उदाहरणं किमस्ति? नरव्या वदन्तु। मेघ इति बादल। बादल श्यामः यानी काला रंग बोल सकते हैं ना? हाँ, काला रंग ही बोलेंगे। मतलब बादल की तरह श्याम वर्ण होता है ना, वो काला भी नहीं होता है, श्यामला होता है। मतलब जो भी वर्ण है वो श्याम वर्ण कहा गया, काले को ही कह दिया गया है ना। मेघ की तरह श्याम है, यह वही है मेघ श्याम। अयम मेघ श्याम, ऐसा व्यवहार जब करते हैं है ना, कोई है उसको बोल दिया हमने अयम मेघ श्याम, तो वहां पे कर्मधारय है, अन्य पदार्थ नहीं है। जो मेघ श्याम है वही, उसी को मेघ श्याम शब्द से कहा गया। यहाँ मेघ इव श्याम यह कश्चन अन्य, ऐसा अभिप्रेत नहीं है। अयम मेघ श्याम है ना, इसलिए उसी अर्थ को कहना है हमको। प्रथमांत है, दोनों का वाच्य एक है। ऐसे बोल सकते हैं ना, कोई विद्यार्थी बैठा है तो उसको हम बोलेंगे मेघ श्यामः अस्ति। हाँ, वक्तुं शक्नुमः। हाँ, करेक्ट अस्ति। अयं मेघश्यामः अस्ति। सम्यक् अस्ति, सम्यक्। तर्हि पुनः द्वितीयम् अग्रे पश्यामः। उपमान उत्तरपदः, अस्य पुनः नाम्ना स्पष्टम् अस्ति खलु। अत्र पूर्वपदम् उपमानबोधकम् अस्ति, पुनः अस्मिन् समासे उपमान उत्तरपद कर्मधारयः यः भवति तत्र उत्तरपदम् उपमानबोधकं भवति। सम्यक्। नरव्याघ्रः इति उदाहरणम् अस्ति। नरः व्याघ्रः इव, अत्र बहु क्लेशः नास्ति। सम्यक्। श्यामः मेघः इव, एवं कुर्मश्चेत् अत्रापि क्लेशः नास्ति। अत्र नरव्याघ्रः इव, अत्र तु क्लेशः नास्ति खलु, नरः अस्ति, सः कीदृशः वर्तते? व्याघ्रः इव वर्तते। सम्यक्। अत्र अन्यपदार्थः नास्ति खलु, नरः उच्यते, पुनः व्याघ्रः इव नरः अस्ति। अर्थात कश्चन वीरपुरुषः अस्ति चेत् तस्य कृते नरव्याघ्रः इति व्यवहर्तुं शक्यते अस्माभिः। वक्तुं शक्यते खलु। नरः व्याघ्रः इव इत्युक्ते यादृशः व्याघ्रः अस्ति शौर्ययुतः तादृशः अयं नरः इति अस्माकम् अभिप्रायः अस्ति। पुनः समस्तं पदं किम् अस्ति अत्र? नरव्याघ्रः। पुनः उत्तरपदं किम् अस्ति अत्रापि? वदन्तु वदन्तु। व्याघ्रः। पुनः व्याघ्रः इति उपमानबोधकम् अस्ति खलु, व्याघ्रः इव इति वक्तुम् इच्छामः। तर्हि उपमानमस्ति खलु, उपमेयः कः? नरः अस्ति। सम्यक्। तर्हि उपमान उत्तरपदम् अस्ति, पुनः नरः व्याघ्रः इव वर्तते। अत्र वाच्यं भिन्नं नास्ति खलु, नरः एव व्याघ्रः इव अस्ति, एतदस्ति खलु। अतः अत्र क्लेशः न, कर्मधारय समासः अस्ति, प्रथमान्तं पदम् अस्ति, उत्तरपदं केवलम् उपमानबोधकं वर्तते। सम्यक्। कश्चन प्रश्नः? वदन्तु। अत्र उपमेय कः अस्ति? नरः। हाँ, व्याघ्रः इव अस्ति नरः। पुनः श्यामः कीदृशः? मेघः इव। उपरि अपि पश्यामश्चेत् अत्र उपमेयः श्यामः अस्ति, वर्णः। वर्णस्य उपमा कृते उपमा दीयते, मेघः इव अयं श्यामवर्णः अस्ति। अयम् अस्ति अभिप्रायः मेघश्यामः इत्यत्रापि। पुनः नरव्याघ्रः इत्यत्र व्याघ्रः इव कः अस्ति? नरः। सम्यक्। नरव्याघ्रः। अत्र उपमान उत्तरपद कर्मधारयः वर्तते। स्पष्टमस्ति? सम्यक्। पुनः अग्रे पश्यामः। अग्रे अवधारण पूर्वपदः कर्मधारयः अस्ति। अस्य उदाहरणम् अस्ति विद्याधनं। किम् उदाहरणं वर्तते? विद्याधनं। विद्याधनं एतस्य विग्रहवाक्यं किम् अस्ति? विद्या एव धनं। सम्यक्। विद्या एव धनं। तर्हि विद्या एव, एतद् अवधारणं कृतम् अस्ति खलु, लिमिटेशन् यद् उच्यते, सीमाङ्कनं यद् उच्यते। विद्या एव धनम् अस्ति, अन्यत् किमपि धनं नास्ति, अयम् अभिप्रायः अस्ति खलु अस्य। तर्हि विद्याधनम् इति पदस्य विग्रहवाक्यम् अथवा अर्थं पश्यामश्चेत् विद्या एव धनम्,
अत्र समस्ते पदे पूर्वपदं किम् अस्ति? विद्यापदम् अस्ति। सम्यक्। अनेन किं सूच्यते? एतद् इत्युक्ते अवधारणं सूच्यते खलु। विद्या एव धनम् अस्ति, अन्यत् किमपि धनं नास्ति। अवधारणं कृतम् अस्ति, लिमिटेशन् कृतम् अस्ति, विद्या एव धनं वर्तते। सम्यक्। अतः अवधारण पूर्वपद कर्मधारय समासः विद्यते अयम्। सम्यक् अस्ति? स्पष्टम् अस्ति? सम्यक्। पुनः अत्र तु संघटते खलु विद्याधनम्, एतत् उत्तरपदार्थप्रधानः तत्पुरुषः, एतद् लक्षणम् अत्र संघटते। वस्तुतः पश्यन्तु, यद् लक्षणम् अस्माभिः स्वीकृतं खलु पूर्वपदार्थप्रधानः उत्तरपदार्थप्रधानः, तत्र सर्वत्र प्रायेण इति योज्यते सिद्धान्तपक्षे। इत्युक्ते प्रायशः एवं दृश्यते, सर्वत्र एवम् अस्ति एतन् न। सम्यक्। अतः क्वचित् क्वचित् अस्माभिः भेदः दृष्टः। सम्यक् अस्ति? प्रायेण, सामान्यतया तद्दृश्यते। सम्यक् अस्ति? तत्र सर्वत्र प्रायेण इति योजयन्ति चेत् सिद्धान्तभूतः भवति तत्। सम्यक्। पुनः संभावना पूर्वपदः अस्ति। संभावना सूच्यते। आम्र इति वृक्षः इत्युक्ते संभावितः अस्ति, भवितुम् अर्हति। आम्र इति वृक्षः अथवा आम्रवृक्षः अस्ति वा इत्येवम् अभिप्रायः अस्ति। संभावना सूच्यते। आम्रवृक्षः, अनेन पदेन आम्रवृक्षः अस्ति इत्येवं निश्चयेन न उच्यते, अपि तु आम्र इति वृक्षः इति संभावना क्रियते कि आम्रवृक्षः अस्ति वा, तस्मिन् अर्थे आम्रवृक्षः इति समासः कृतः अस्ति। अत्र पुनः कर्मधारय समासः विद्यते, संभावना पूर्वपदः। सम्यक् अस्ति? अस्तु। पुनः अग्रे चलामः। अग्रिमः भेदः यः अस्ति सः मध्यम पदलोपः कर्मधारयः अस्ति। इत्युक्ते तादृशः कर्मधारय समासः, कर्मधारय समासस्य सामान्यं लक्षणं समानविभक्तिकत्वं पदद्वयं भवति, द्वयोः वाच्यं समानं, पुनः द्वयोः पदयोः विभक्तिः प्रथमा भवति सामान्येन। पुनः यत्र विग्रहवाक्ये यत् मध्यमं पदं दृश्यते, पूर्वपदम् उत्तरपदं तु तत्र भवत्येव विग्रहवाक्ये, समस्ते पदे यत् यत् पदम् अस्ति तद् विग्रहवाक्येपि अस्ति, यतोहि स्वपदविग्रहः अत्र भवति। पुनः विग्रहवाक्ये किञ्चन पदं भवति यस्य लोपः भवति, तादृशं कार्यं यत्र भवति तदुच्यते मध्यम पदलोपः। अत्र पश्यन्तु, शाकपार्थिवः इति समासः वर्तते। समस्तं पदं किं? शाकपार्थिवः। अत्र पूर्वपदं किम् अस्ति? शाक अस्ति, पुनः पार्थिवः अस्ति, द्वितीयं पदं पार्थिव इति अस्ति खलु। प्रथमः शब्दः शाक इति दृश्यते, पुनः द्वितीयः शब्दः। आं वदन्तु। अस्तु, तर्हि पुनः शाक अस्ति, पार्थिव अस्ति, पदद्वयं यत् समासे अस्ति। पुनः विग्रहवाक्ये पश्यन्तु, शाकप्रियः पार्थिवः। शाकप्रियः पार्थिवः। अत्र मध्ये एकः प्रिय इति पदम् एकं पदं दृश्यते, प्रियः इति पदं दृश्यते खलु विग्रहवाक्ये, अस्य लोपः भवति। सम्यक्। एतादृशः अपि कर्मधारय समासः दृश्यते। शाकप्रियः पार्थिवः, अत्र प्रियपदस्य लोपः। पार्थिवः इत्युक्ते कः अर्थः? राज्ञः कृते पार्थिव शब्दस्य प्रयोगः कर्तुं शक्यते। पृथिव्याः अयम् इति पार्थिवः, एवं कृत्वा कर्तुं शक्यते खलु। पृथिवी सम्बद्धः यः अस्ति सः पार्थिव उच्यते। सम्यक्। पृथिव्या निर्मितः, एवं वा वक्तुं शक्नुमः। शाकप्रियः पार्थिवः इति विग्रहवाक्यमस्ति। अत्र मध्यं यत् पदमस्ति, मध्ये यत् पदमस्ति प्रिय इति पदं, तस्य लोपः भवति। पुनः शाकपार्थिव इति समस्तं पदं भवति। एतादृशः समासः किमुच्यते? मध्यम पदलोपः यत्र जातः, मध्यम पदलोपी समासः उच्यते, अथवा मध्यम पदलोपः कर्मधारयः उच्यते। सम्यक् अस्ति? अस्तु महोदय, शाकपार्थिव इत्युक्ते तादृशः वेजिटेरियन् एनिमल् आल्सो इट् केन् बी। पार्थिवः कश्चनापि भवितुम् अर्हति। पृथिव्याः अयं, पृथिव्याः यः कश्चनपि अस्ति तस्य कृते पार्थिवशब्दस्य प्रयोगः कर्तुं शक्यते। वेजिटेरियन् पार्थिवः अयं पृथ्वी निर्मितः पृथिव्याः अयं
पृथिव्याः अयम् इत्युक्ते पृथिवी सम्बद्धः भवितुम् अर्हति, पृथिव्या जातः भवितुम् अर्हति, पार्थिवः कश्चन वृक्षः अपि वक्तुं शक्यते खलु। तत्र भवः, तत्र जातः, पुनः तस्य निवासः, एतेषु अर्थेषु पार्थिवशब्दः वक्तुं शक्यः। सम्यक्। तर्हि तादृशः पार्थिवः, वेजिटेरियन् बहु उत्तमम् उक्तं, शाकपार्थिवः इति संस्कृतशब्दः तस्य कृते प्रयोक्तुं शक्यः अस्माभिः। सम्यक् अस्ति। पुनः अग्रे चलामः। मयूरव्यंसकादिः अन्तिमः भेदः यः अस्ति सः, तस्य एकम् उदाहरणम् अत्र स्वीक्रियते। देशान्तरम् इति पदं तत्र दत्तमस्ति। यद्यपि एतन् निपातितं, देशान्तरम् इति पदं प्रयुज्यते, अस्य पुनः अन्यो देशः इति प्रयोगः न क्रियते कदापि। एतद् वाक्यं कदापि प्रयोक्तुं न शक्यते, देशान्तरम् इति शब्दः एव प्रयुज्यते, किन्तु एतस्य विग्रहकल्पना क्रियते, अन्यः देशः देशान्तरम्। सम्यक्। तर्हि पदद्वयं प्रथमान्तम् अस्ति इति कृत्वा कर्मधारये। अयं यः मयूरव्यंसकादिगणे पठितः शब्दः अस्ति, देशान्तरम् इति शब्दः, तत् कर्मधारये अन्तर्भावः तस्य भवितुम् अर्हति इति कृत्वा मयूरव्यंसकादेः कर्मधारयः इत्येवं प्रकारेण तत्र व्यवहारः कृतः अस्ति। अस्य गणस्य पुनः प्रथमः शब्दः अस्ति। व्यंजक जो है इसका कोई विग्रह वाक्य नहीं होता है, मतलब विग्रह वाक्य कल्पना तो की है हमने, कल्पना के आधार पर हमने उन शब्दों को समास भेद में अंतर्भूत किया है, लेकिन जो शब्द पढ़े हैं ना उस गण में, उस शब्द का केवल प्रयोग होगा, उसके विग्रह वाक्य का हम प्रयोग नहीं कर सकते हैं। जबकि इन जगहों पे क्या है, नील मेघः कहने की जगह नीलः मेघः भी कह सकते हैं। वैयाकरण खसूची, ये समस्त पद प्रयोग करने के स्थान पर वैयाकरणश्चासौ खसूची, ये भी हम वाक्य में प्रयोग कर सकते हैं, पर देशांतरम की जगह अन्यो देशः प्रयोग नहीं करेंगे, देशांतरम शब्द का प्रयोग करेंगे, क्योंकि ये इस अर्थ में निपातन किया गया है इसका। ठीक है, सम्यक् अस्ति। अयं कश्चन भेदः अस्ति। अत्र अयार्थ इति उच्यते वा? किमिति पुनः वदन्तु। अर्ह इति धातु, क्या फिर से बताइए। कल्पना करने के लिए कौन सी धातु है? कल्पना करने के लिए शब्द हमने अन्य देशः, इस अर्थ में देशांतर शब्द को निष्पादित किया है। होता क्या है, जो निपातन किए जाते हैं ना, निपातन का अर्थ समझ लेंगे थोड़ा सा, कि निपातन वो होता है जब जो भी शब्द बन रहे हैं, व्याकरणे यह कश्चन अपि शब्दः निष्पद्यते तत्र सूत्रम प्रवर्तते, कुछ सूत्र प्रवृत्त होते हैं, कुछ कार्य होते हैं, है ना। फिर उसमें शब्दों में विकार होता है, विभक्ति का लोप करने वाला कोई सूत्र है, विभक्ति लाने वाला कोई सूत्र है, उनको जोड़ने वाला कोई सूत्र है, कोई फॉर्मूला है उसके लिए। पर जो निपातन होता है ना, निपातन में ऐसा होता है कि जो शब्द कह दिया गया हमको वो प्रयोग कर लेना है बस। फिर उसके बीच में क्या प्रक्रिया है ना, उसमें कौन कौन सा फॉर्मूला लगा ये हम नहीं सोचते, है ना। ये सोचना निषिद्ध है, क्योंकि फॉर्मूलों के आधार पर वो सटीक बैठता नहीं है, बन नहीं पाता, है ना। फॉर्मूलों के आधार पर नहीं बन पाता, इसलिए निपातन जो है वो बिना सूत्रों के ही वो शब्द सिद्ध हैं ऐसा माना जाता है ना। वहां सूत्रों की प्रवृत्ति नहीं की जाती। सूत्र प्रवृत्ति होने के बाद हो सकता है कुछ और बनना चाहिए, लेकिन शब्द वो प्रयोग करना है ऐसा शास्त्रकार का निर्देश है ना। ये समझना चाहिए निपातन का अर्थ। अस्तु, तर्हि एतत् कर्मधारयस्य उदाहरणानि स्पष्टानि? सम्यक् अस्ति? आम् महोदये। पुनः इत्युक्ते तत्पुरुषस्य सामान्य तत्पुरुषः, कर्मधारय तत्पुरुषः, द्विगुः लघु अस्ति, अतः सामान्यं चर्चयामः। द्विगुसमासे किं भवति? तृतीयः भेदः कर्मधारयस्य अस्माभिः चर्चितः आसीत् द्विगुः इति। सम्यक्। द्विगुसमासे पूर्वपदं संख्यावाचकम् एव भवति सर्वदैव, एषः कश्चन नियमः अस्ति। पूर्वपदं संख्यावाचकम् अस्ति, पुनः उत्तरपदार्थप्रधानः अस्ति चेत् द्विगु तत्पुरुष समासः वक्तुं शक्यः। सम्यक्। यथा पञ्चानां पात्राणां समाहारः इत्यस्मिन् अर्थे पञ्चपात्रम् इति प्रयोगः निष्पन्नः अस्ति, समस्तं पदमस्ति पञ्चपात्रम्। यहाँ पूर्वपद पञ्च इति पदमस्ति,
पंच इति पदम संख्यावाचकम खलु? आम संख्यावाचक है ना। और कहना क्या है, पंच पात्र एतस्मिन् समस्ते पदे प्राधान्यं कस्य अस्ति? पात्र इति पदस्य अस्ति खलु। पात्रम् अस्ति, कीदृशम् अस्ति? पंचपात्रम् अस्ति। पंचानां पात्राणां समाहारः। पूजने अस्माभिः प्रयुज्यते खलु पंचपात्रम्। आचमनी भवति, पुनः जलाय एक तद् भवति, पुनः जलस्थापनाय किञ्चन पात्रं भवति। तादृशं पंचपात्रम् अस्ति। पंचानां पात्राणां समाहारः पंचपात्रम् इति उच्यते। अत्र प्रथमं पदं संख्यावाचकम् अस्ति। सामान्येन प्रथमं पदं यत्र संख्यावाचकम् अस्ति तत्र द्विगुसमासः भवति। सम्यक्। पुनः यत्र यत्र भेदः अस्ति तदस्माभिः द्रक्ष्यते। पुनः द्वितीयम् उदाहरणं पश्यन्तु, चतुर्युगम्। अत्र युगम् इति प्रधानं खलु, युगं वक्तव्यम् अस्ति। पुनः कीदृशं युगम् अस्ति? चतुर्युगम् अस्ति। अर्थात् चतुर्णां युगानां समाहारः एव किमुच्यते? चतुर्युगम्। सम्यक् अस्ति? सम्यक्। 4 युगों का समूह क्या कहा जाता है? चतुर्युग। पुनः सप्ताह, सप्ताह शब्दः अस्माभिः उपयुज्यते खलु। सप्ताहे एकस्मिन् दिवसे कक्षा भवति, रविवासरे एव कक्षा भवति। तर्हि सप्ताह शब्दे कः समासः? सप्तानाम् अह्नां समाहारः। इत्युक्ते अह्नि यद् अस्ति तत् तस्य संख्या तत्र 7 अस्ति। सोमवासरः, भौमवासरः, बुधवासरः, पुनः गुरुवासरः, शुक्रवासरः, शनिवासरः, पुनः रविवासरः। सम्यक्। सप्तानाम् अह्नां समाहारः किमुच्यते? सप्ताहः। सम्यक् अस्ति। प्रथमं पदं संख्यावाचकम् अस्ति खलु। पुनः अहः एतस्य अर्थः प्रधानम् अस्ति। दिवसः वाचनं करणीयम् अस्माभिः। इत्युक्ते कतीनां दिवसानां समाहारः अस्ति अयं? सप्तानाम् अह्नां समाहारः अस्ति, अतः सप्ताहः इत्युच्यते। सम्यक्। तथैव त्रिभुवनम् इत्यस्य कः अर्थः अस्ति? भुवनम् इति अर्थः प्रधानम् अस्ति। पुनः कति भुवनानि सन्ति? त्रिभुवनम् इति उच्यते चेत् त्रयाणां भुवनानां समाहारः। सम्यक्। त्रिभुवनम् इति पदं निष्पद्यते। सम्यक्। अत्र सर्वत्र पश्यन्तु, प्रथमं पदं संख्यावाचकम् अस्ति खलु। संख्यावाचकं प्रथमं पदं, पुनः उत्तरपदार्थ प्रधानः अस्ति। अतः तत् द्विगु तत्पुरुषसमासः इति व्यवहर्तुं शक्यते। संख्यापूर्वो द्विगुः इति निर्देशः वर्तते। सम्यक् अस्ति? एतावता स्पष्टम् अस्ति? पुनः अग्रे पूर्वपद संख्यावाचक। हाँ, पूर्व पद संख्यावाचक अगर होगा तो वो द्विगु समास होगा। उत्तर पद जो है वो, उत्तर पद कुछ भी हो सकता है, संख्यावाचक नहीं होगा। बस पूर्व पद केवल संख्यावाचक होगा, है ना। तत्पुरुष का भेद है, हाँ, ये उत्तर पदार्थ प्रधान प्रायशः देखने को मिल जाता है। संख्या होगी प्रथम पद के द्वारा, है ना। वैसे तो हमको समाहार अर्थ प्रधान है यहाँ पे, सबका जो समूह है वो कहना है, समुदित ग्रुप को कहना है हमको सप्ताह। लेकिन उसमें दिन है ना, सप्ताह में अलग अलग दिन है, दिनों को कहना है, दिनों का समाहार है, युगों का समाहार है, पात्रों का समाहार है, भुवनों का समाहार है ना। ऐसा करके उत्तर पदार्थ प्रधान कथनचित यहाँ समन्वय कर सकते हैं। सम्यक अस्ति। पर यहाँ पर जो चीज जो हमको समझ लेना है, कुछ अपवाद है ना। कहीं कहीं पर क्या होता है, पूर्व पद संख्यावाचक होगा लेकिन उत्तर पद कैसा है उसके आधार पर समास बदल जाता है। 2 स्थल ऐसे देखने को मिलते हैं, बाकी तो और भी दिख सकते हैं, लेकिन जो प्रचलित है, जो समझना जरूरी है उसको समझ लें कि जब उत्तर पद कोई नदीवाचक होगा, है ना, पूर्व पद संख्यावाचक होगा और उत्तर पदम नदीवाचकम भवति, तदानीं द्विगु समासः नास्ति। सम्यक्। पूर्व पदम संख्यावाचक, पंचनद्यः, हाँ, सप्तगंगम, गंगा इति पदम नदीवाचकम अस्ति। तो यहाँ पर अव्ययी भाव समास का ये भेद होता है ना। ये बहुत पूछते हैं, जब हमको सामान्य पता होता है ना तो विशेष की चर्चा लोग करते हैं। तो जब भी नदीवाचक उत्तर पद हो और संख्यावाचक पूर्व पद हो तो उसको कभी द्विगु नहीं कहना है, वो अव्ययी भाव का एक भेद है ना। ये नदी के संदर्भ में ही ये है अपवाद। हाँ, नदी के संदर्भ में ही है। एक अपवाद ये है। दूसरा भी अपवाद है वंशवाचक अगर हो,
है ना। दूसरा पद प्रथम पदम संख्यावाचकम द्वितीयं पदम उत्तर पदम यदि वंशवाचकम अस्ति चेदपि द्विगु समासः नास्ति। उत्तर पद को हमको देखना है, अगर नदीवाचक है या फिर वंशवाचक है तो द्विगु समास नहीं है। अन्य कस्यापि वाचकम अस्ति चेत द्विगु समासः अस्ति इति वक्तुं शक्नुमः। नदीं विहाय कस्यापि वाचकम अस्ति चेत द्विगु समासः, पुनः वंशवाचकम नास्ति चेदपि द्विगु समासः, किंतु प्रथमं पदं संख्यावाचकम अपेक्षितम्। सम्यक कह सकते हैं, है ना। वंश के इसलिए कोई उदाहरण होगा जैसे? हाँ, वंश के लिए इन्होंने द्विमुनि व्याकरण का, अब वंश भी ना दो तरह से लिए हैं, एक तो विद्या के द्वारा भी वंश लिया जाता है और जन्म से भी वंश लिया जाता है ना। द्विमुनि जो है विद्या के द्वारा वंश लिया जाता है। द्विमुनि व्याकरण, त्रिमुनि व्याकरण, जो अभी व्याकरण प्रचलित है ना, यद व्याकरणं वयं पठामः तत् त्रिमुनि व्याकरणम् अस्ति। पुनः द्विमुनि व्याकरणम् अपि अस्ति। तर्हि द्विमुनि शब्दः निष्पद्यते। द्वौ मुनि वंश्यौ अस्मिन् अर्थे द्विमुनि शब्दः निष्पद्यते। यहाँ जो मुनि वंशवाचक हैं, ये दो मुनियों का वंश है, एक वंशवाचक है। संख्यावाचक पूर्व पद है, पर मुनि शब्द जो है ये वंश को कहने के लिए है कि मुनियों का वंश जो है वो यहाँ पे अभिप्रेत है कहना। इसलिए वंशवाचक उत्तर पद है मुनि शब्द, मुनियों का वंश, दो मुनियों का वंश ऐसा कहना है। अतः वंशवाचक द्वितीय पद है और पूर्व पद संख्यावाचक है, तो भी ये द्विगु समास नहीं होगा। अन्य कहीं भी नदीवाचक को छोड़कर और वंशवाचक को छोड़कर उत्तर पद कैसा भी हो और पूर्व पद संख्यावाचक हो तो द्विगु समास है, ऐसा सामान्य न कह सकते हैं। स्पष्टम अस्ति? स्पष्टम अस्ति? नहीं, ये नदी के लिए आप जरा फिर से बताएंगे, सप्ताह नाम। हाँ, नदी के लिए देखिए, अभी हमने सामान्य चर्चा की ना कि द्विगु समास किसको कहते हैं, जब पूर्व पद संख्यावाचक होता है ना। तो उत्तर पद कैसा है ये तो हमने कहा नहीं, है ना। पात्र शब्द हो, युग शब्द हो, अह शब्द हो, भुवन शब्द हो, हमने देख लिया। उत्तर पद, लेकिन उत्तर पद के विषय में नियमन है, जब उत्तर पद नदी का वाचक होगा तो वो द्विगु समास नहीं है, ये निषेध है ना। वो अव्ययी भाव समास है क्योंकि, है ना, अव्ययी भाव समास में उसका अंगीकार किया गया है। पूर्व पद संख्यावाचक हो और उत्तर पद नदीवाचक हो। जैसे सप्तगंगम, ये यहाँ पे उदाहरण हमने लिया है ना, सप्तानाम गंगानाम समाहारः, 7 गंगाओं का जहाँ समाहार है। सामान्यतया नद्याः कृते गंगा शब्दस्य प्रयोगः कृतः स्यात्। पुनः 7 जगह के जलों का समाहार है जहाँ, वो सप्तगंगम है ना, संगम ऐसा कहते हैं ना। कि यहाँ पे 3 नदियों का संगम है, ऐसा प्रयोग करते हैं ना। वैसे ही सप्तानाम गंगानाम समाहारः, यहाँ सप्तगंगम में द्वितीय पद जो है उत्तर पद नदीवाचक है ना, नदी की संज्ञा है गंगा, है ना, इसलिए उत्तर पद नदीवाचक है, इस कारण से ये द्विगु समास नहीं कहा जाएगा, अपितु ये अव्ययी भाव है, ऐसा स्पष्ट हमको कहना है। ठीक है, स्पष्टमस्ति? वदन्तु वदन्तु कृपया। आं महोदये, स्पष्टमस्ति। तर्हि अत्रैव विरमामः अथवा अग्रे चलामः? वदन्तु। वदन्तु। अस्तु, तर्हि अत्रैव विरमामः। प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति इदानीम्। इतः परं पुनः एतस्य, ये द्विगु का यही एक है और मतलब द्विगु समास जो है वो समाप्त है। हाँ, द्विगु समासः समाप्तः। द्विगोः पुनः अन्यः भेदः नाङ्गीकृतः। पुनः नये प्रभृतयः सन्ति। समाहार द्विगु तद्धितार्थ इत्यादिकं स्वीकृतम् अस्ति, किन्तु सामान्यतया एतद् वयम् अवगच्छामः इदानीम्। इतोपि पुनः विस्तारः तु शास्त्रे अस्ति एव, सम्यक्, किन्तु सामान्यतया एतत् जानीमश्चेत् अस्माभिः भेदः कर्तुं शक्यते। अतः एतावता एव उक्तमस्ति। सम्यक् महोदय, तत्र कः समासः अस्ति? अव्ययी भाव समासः अस्ति। हाँ, सप्तगंगम इत्यत्र, पुनः द्विमुनि इत्यत्र अव्ययी भाव समासः अस्ति। सम्यक्, अयम् अव्ययी भाव समासस्य भेदः अस्ति। यतोहि संख्यावाचकं पूर्वपदम् अस्ति खलु, अतः अस्माकं सन्देहः भवति। अतः
एतत् पृथक् कृत्वा अत्र उक्तम् अस्ति। सम्यक् अस्माकम् अवधानं भवति अत्र चेत् सम्यक् अस्ति। पुनः अत्रैव विरमामः। इदानीं प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति। पुनः अग्रिम रविवासरे अस्माभिः पुनरपि अग्रे विषयः चर्चयिष्यते। तत्र पुनः नयप्रभृतयः इति